नमो नमः मित्रेभ्यः। अद्य अहं नमो नमः इति विषयम् अवलम्ब्य किञ्चित् वदामि। आम्, सर्वे सावधानेन शृण्वन्तु। नमः शिवाय नमः, नमः हरये नमः, नमः गुरवे नमः, नमः मात्रे नमः, नमः पित्रे नमः, नमः गंगायै नमः, नमः सरस्वत्यै नमः, नमः भगवते नमः। किं भवति? परिवर्तनं भवति। शब्दरूपस्य परिवर्तनं भवति। कारणं ह्रस्व अकारान्त शब्दस्य कृते शिव, नर, गज, नारायण किं भवति? नारायणाय नमः, शिवाय नमः। परन्तु ह्रस्व इकारान्त शब्दस्य कृते तथैव न भवति। तत्र परिवर्तनमस्ति। किं भवति? हरये नमः, अग्नये नमः। परन्तु ह्रस्व उकारान्त शब्दस्य कृते विष्णु, गुरु, साधु, विष्णवे नमः, गुरवे नमः। ऋकारान्त शब्दस्य कृते मातृ, पितृ, सवित्री, सवित्रे नमः, मात्रे नमः, पित्रे नमः, माताय नमः न। अनन्तरं स्त्रीलिङ्गशब्दस्य कृते आकारान्त स्त्रीलिङ्गशब्दस्य कृते किं भवति? दुर्गा, रमा। किं भवति? दुर्गायै, रमायै एवं गंगायै नमः। तथैव दीर्घ इकारान्त स्त्रीलिङ्गशब्दस्य कृते पार्वती, सरस्वती, सरस्वत्यै नमः, पार्वत्यै नमः, नद्यै नमः एवं परिवर्तनं भवति। इत्युक्ते अहं वदामि। व्यञ्जनान्त शब्दस्य कृते यथा भगवत्, भगवते नमः एवं भवति। सर्वे सावधानेन यदा पूजां कुर्वन्ति तर्हि मस्तके स्मरणे नीत्वा एव कुर्वन्तु इति। अस्तु, अहं समयस्तु स्वल्पः, इत्युक्ते अहं विरमामि। परन्तु सूत्रमस्ति नमः शब्दयोः